अथ 90तमः सर्गः। सहताश्वो महातेजा भूमौ तिष्ठन्निशाचरः इन्द्रजित्परमक्रुद्धः सम्प्रजज्वालतेजसा तौ धन्विनौ जिघांसन्तावन्योन्यमिषुभिर्भृशम् विजयेनाभिनिष्क्रान्तौ वने गजवृषाविव निबर्हयन्तश्चान्योन्यम् ते राक्षसवनौकसः भर्तारम् न जहुर्युद्धे सम्पतन्तस्ततस्ततः ततस्तान् राक्षसान् सर्वान् हर्षयन् रावणात्मजः स्तुन्वानो हर्षमाणश्च इदम् वचनमब्रवीत् तमसा बहुलेनेमाः संसक्ताः सर्वतो दिशः नेह विज्ञायते स्वो वा परो वा राक्षसोत्तमाः धृष्टम् भवन्तो युध्यन्तु हरीणाम् मोहनाय वै अहम् तु रथमास्थाय आगमिष्यामि संयुगे तथा भवन्तः कुर्वन्तु यथेमे हि वनौकसः न युध्येयुर्महात्मानः प्रविष्टे नगरम् मयि इत्युक्त्वा रावणसुतो वञ्चयित्वा वनौकसः प्रविवेश पुरीम् लङ्काम् रथहेतोरमित्रः सरथम् भूषयित्वाथ रुचिरम् हेमभूषितम् प्रासासि शरसंयुक्तम् युक्तम् परमवाजिभिः अधिष्ठितम् हयज्ञेन सूतेनाप्तोपदेशिना आरुरोह महातेजा रावणिः समितिञ्जयः स राक्षसगणैर्मुख्यैर्वृतो मन्दोदरीसुतः निर्ययौ नगराद्वीरः कृतान्तबलचोदितः सोऽभिनिष्क्रम्य नगरादिन्द्रजित्परमौजसा अभ्ययाज्जवनैरश्वैर्लक्ष्मणम् स विभीषणम् ततो रथस्थमालोक्य सौमित्री रावणात्मजम् वानराश्च महावीर्या राक्षसश्च विभीषणः विस्मयम् परमम् जग्मुर्लाघवात्तस्य धीमतः रावणिश्चापि सङ्क्रुद्धो रणे वानरयूथपान् पातयामास बाणौघैः शतशोथसहस्रशः समण्डलीकृतधनु रावणिः समितिञ्जयः हरीनभ्यहनत्क्रुद्धः परम् लाघवमास्थितः ते वध्यमाना हरयो नाराचैर्भीमविक्रमाः सौमित्रिम् शरणम् प्राप्ताः प्रजापतिमिव प्रजाः ततः समरकोपेन ज्वलितो रघुनन्दनः चिच्छेदकार्मुकम् तस्य दर्शयन् पाणिलाघवम् सोऽन्यत्कार्मुकमादाय सज्जम् चक्रे त्वरन्निव तदप्यस्य त्रिभिर्बाणैर्लक्ष्मणो निरकृन्तत अथैनम् छिन्नधन्वानमाशीविषविषोपमैः विव्याधोरसि सौमित्री रावणिम् पञ्चभिः शरैः ते तस्य कायम् निर्भिद्य महाकार्मुकनिःसृताः निपेतुर्धरणीम् बाणा रक्ता इव महोरगाः सच्छिन्नधन्वा रुधिरम् वमन् वक्त्रेण रावणिः जग्राहकार्मुकः श्रेष्ठम् दृढज्यम् बलवत्तरम् स लक्ष्मणम् समुद्दिश्य परम् लाघवमास्थितः ववर्षशरवर्षाणि वर्षाणीव पुरन्दरः मुक्तमिन्द्रजिता तत्तु शरवर्षमरिन्दमः आवारयदसम्भ्रान्तो लक्ष्मणः सुदुरासदम् सन्दर्शयामास तदा रावणिम् रघुनन्दनः असम्भ्रान्तो महातेजास्तदद्भुतमिवाभवत् ततस्तान् राक्षसान् सर्वान् स्त्रिभिरेकैकमाहवे अविध्यत्परमक्रुद्धः शीघ्रास्त्रम् सम्प्रदर्शयन् राक्षसेन्द्रसुतम् चापि बाणौघैः समताडयत् सोऽतिविद्धो बलवता शत्रुणा शत्रुघातिना असक्तम् प्रेषयामास लक्ष्मणाय बहूञ्छरान् तानप्राप्ताञ्छितैर्बाणैश्चिच्छेदपरवीरः सारथेरस्य चरणे रथिनो रथसत्तमः शिरोजहारधर्मात्मा भल्लेनानतपर्वणा असूतास्ते हयास्तत्र रथमूहुरविक्लवाः मण्डलान्यभिधावन्त्य ततद्भुतमिवाभवत् अमर्षवशमापन्नः सौमित्रिर्दृढविक्रमः प्रत्यविध्यद्धयांस्तस्य शरैर्वित्रासयन् रणे अमर्षमाणस्तत्कर्म रावणस्य सुतोरणे विव्याधदशभिर्बाणैः सौमित्रिम् तममर्षणम् ते तस्य वज्रप्रतिमाः शराः सर्पविशोपमाः
विलयम् जग्मुरागत्य कवचम् काञ्चनप्रभम् अभेद्य कवचम् मत्वा लक्ष्मणम् रावणात्मजः ललाटे लक्ष्मणम् बाणैः सुपुङ्खैस्त्रिभिरिन्द्रजित् अविध्यत्परमक्रुद्धः शीघ्रमस्त्रम् प्रदर्शयन् तैः पृषत्कैर्ललाटस्थैः शुशुभे रघुनन्दनः रणाग्रे समरश्लाघी त्रिशृङ्ग इव पर्वतः स तथाप्यर्दितो बाणैराक्षसेन तदा मृधे तमाशु प्रतिविव्याध लक्ष्मणः पञ्चभिः शरैः विकृष्येन्द्रजितो युद्धे वदने शुभकुण्डले लक्ष्मणेन्द्रजितौ वीरौ महाबलशरासनौ अन्योन्यम् जघ्नतुर्वीरौ विशिखैर्भीमविक्रमौ ततः शोणितदिग्धाङ्गौ लक्ष्मणेन्द्रजिताबुभौ रणे तौ रेजतुर्वीरौ पुष्पिताविव किंशुकौ तौ परस्परमभ्येत्य सर्वगात्रेषु धन्विनौ घोरैर्विव्यधतुर्बाणैः कृतभावाबुभौ जये ततः समरकोपेन संयुतो रावणात्मजः विभीषणम् त्रिभिर्बाणैर्विव्याधवदने शुभे अयोमुखैस्त्रिभिर्विद्ध्वा राक्षसेन्द्रम् विभीषणम् एकैकेनाभिविव्याधतान् सर्वान् हर्यूथपान् तस्मै दृढतरम् क्रुद्धो जघान गदया हयान् विभीषणो महातेजा रावणेः स दुरात्मनः सहताश्वादमप्लुत्य रथान् निहतसारथेः अथ शक्तिम् महातेजाः पितृव्याय मुमोचः तामापतन्तीम् सम्प्रेक्ष्य सुमित्रानन्दवर्धनः चिच्छेदनिशितैर्बाणैर्दशधा पातयद्भुवि तस्मै दृढतनुः क्रुद्धो हताश्वाय विभीषणः वज्रस्पर्शसमान् पञ्च ससर्जोरसि मार्गणान् ते तस्य कायम् भित्त्वा तु रुक्मपुङ्खानि वित्तगाः बभूवुर्लोहिता दिग्धा रक्ता इव महोरगाः स पितृव्यस्य सङ्क्रुद्ध इन्द्रजिच्छरमाददे उत्तमम् रक्षसाम् मध्ये यमदत्तम् महाबलः तम् समीक्ष्य महातेजा महेशम् तेन संहितम् लक्ष्मणोऽप्याददे बाणमन्यद्भीमपराक्रमः कुबेरेण स्वयम् स्वप्ने यद्दत्तममितात्मना दुर्जयम् दुर्विषह्यम् च सेन्द्रैरपि सुरासुरैः तयोस्तु धनुषी श्रेष्ठे बाहुभिः परिघोपमैः विकृष्यमाणे बलवत्क्रौञ्चाविव चुकूजतुः ताभ्याम् तु धनुषि श्रेष्ठे संहितौ सायकोत्तमौ विकृष्यमाणौ वीराभ्याम् वृषम् जज्वलतु श्रिया तौ भासयन्तावाकाशम् धनुर्भ्याम् विशिखौच्युतौ मुखेन मुखमाहत्य सन्निपेततु रोजसा सन्निपातस्तयोश्चासीच्छरयोर्घोररूपयोः स धूमविस्फुलिङ्गश्च तज्जोऽग्निर्दारुणोऽभवत् तौ महाग्रहसङ्काशावन्योन्यम् सन्निपत्य च सङ्ग्रामे शतधा यातौ मेदिन्याम् चैव पेततुः शरौ प्रतिहतौ दृष्ट्वा तावुभौ रणमूर्धनि व्रीडितौ जातरोषौ च लक्ष्मणेन्द्रजितौ तदा सुसंरब्धस्तु सौमित्रिरस्त्रम् वारुणमाददे रौद्रम् महेन्द्रजिद्युद्धेऽप्यसृजद्युधिनिष्ठितः तेन तद्विहितम् शस्त्रम् वारुणम् परमाद्भुतम् ततः क्रुद्धो महातेजा इन्द्रजित्समितिञ्जयः आग्नेयम् सन्दधे दीप्तम् सलोकम् सङ्क्षिपन्निव सौरेणास्त्रेण तद्वीरो लक्ष्मणः पर्यवारयत् अस्त्रम् निवारितम् दृष्ट्वा रावणिः क्रोधमूर्च्छितः आददे निशितम् बाणमासुरम् शत्रुदारणम् तस्माच्चापाद्विनिष्पेतुर्भास्वराः कूटमुद्गराः शूलानि च भुषुण्ड्यश्च गदाः खड्गाः परश्वधाः तद्दृष्ट्वा लक्ष्मणः सङ्ख्ये घोरमस्त्रमथासुरम् अवार्यम् सर्वभूतानाम् सर्वशस्त्रविदारणम् माहेश्वरेण द्युतिमांस्तदस्त्रम् प्रत्यवारयत् तयोः समभवद्युद्धमद्भुतम् रोमहर्षणम् गगनस्थानि भूतानि लक्ष्मणम् पर्यवारयन् भैरवाभिरुते भीमे युद्धे वानररक्षसाम् भूतैर्बहुभिराकाशम् विस्मितैरावृतम् बभौ
ऋषयः पितरो देवा गन्धर्वगरुडोरगाः शतक्रतुम् पुरस्कृत्य ररक्षुर्लक्ष्मणम् रणे अथान्यम् मार्गणः श्रेष्ठम् सन्दधे राघवानुजः हुताशनसमस्पर्शम् रावणात्मजदारणम् सुपत्रमणुवृत्ताङ्गम् सुपर्वाणम् सुसंस्थितम् सुवर्णविकृतम् वीरः शरीरान्तकरम् शरम् दुरावारम् दुर्विषहम् राक्षसानाम् भयावहम् आशीविषविषप्रख्यम् देवसङ्घैः समर्चितम् येन शक्रो महातेजा दानवानजयत्प्रभुः पुरा देवासुरे युद्धे वीर्यवान् हरिवाहनः अथैन्द्रमस्त्रम् सौमित्रिः संयुगेष्वपराजितम् शरश्रेष्ठम् धनुश्रेष्ठे विकर्षन्निदमब्रवीत् लक्ष्मीवान् लक्ष्मणो वाक्यमर्थसाधकमात्मनः धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनम् जहि रावणिम् इत्युक्त्वा बाणमाकर्णम् विकृष्यतमजिह्मगम् लक्ष्मणः समरे वीरः ससर्जेन्द्रजितम् प्रति ऐन्द्रास्त्रेण समायुज्य लक्ष्मणः परवीरः तच्छिरः सशिरस्त्राणम् श्रीमज्ज्वलितकुण्डलम् प्रमथ्येन्द्रजितः कायात् पातयामास भूतले तद्राक्षसतनूजस्य भिन्नः स्कन्धम् शिरो महत् तपनीयनिभम् भूमौ ददृशे रुधिरोक्षितम् हतः स निपपाताथ धरण्याम् रावणात्मजः कवची सशिरस्त्राणो विप्रविद्धशरासनः चुक्रुषुस्ते ततः सर्वे वानराः स विभीषणाः हृष्यन्ते निहते तस्मिन् देवा वृत्रवधे यथा अथान्तरिक्षे देवानाम् ऋषीणाम् च महात्मनाम् जज्ञेथ जयसन्नादो गन्धर्वाप्सरसामपि पतितम् समभिज्ञाय राक्षसी सा महाचमूः वध्यमानादिशो भेजे हरिभिर्जितकाशिभिः वानरैर्वध्यमानास्ते शस्त्राण्युत्सृज्य राक्षसाः लङ्कामभिमुखाः सस्रुर्भ्रष्टसंज्ञाः प्रधाविताः दुद्रुवुर्बहुधा भीता राक्षसाः शतशो दिशः त्यक्त्वा प्रहरणान् सर्वे पट्टिशासि परश्वधान् केचिल्लङ्काम् परित्रस्ताः प्रविष्टा वानरार्दिताः समुद्रे पतिताः केचित् पर्वतमाश्रिताः हतमिन्द्रजितम् दृष्ट्वा शयानम् चरणक्षितौ राक्षसानाम् सहस्रेषु न कश्चित् प्रत्यदृश्यत यथास्तम् गत आदित्येनावतिष्ठन्ति रश्मयः तथा तस्मिन्निपतिते राक्षसास्ते गतादिशः शान्तरश्मिरिवादित्यो निर्वाण इव पावकः बभूव स महाबाहुर्व्यपास्तगतजीवितः प्रशान्तपीडा बहुलो विनष्टारिः प्रहर्षवान् बभूव लोकः पतिते राक्षसेन्द्रसुते तदा हर्षम् च शक्रो भगवान् सह सर्वैर्महर्षिभिः जगामनिहते तस्मिन् राक्षसे पापकर्मणि आकाशे चापि देवानाम् शुश्रुवे दुन्दुभिः स्वनः नृत्यद्भिरप्सरोभिश्च गन्धर्वैश्च महात्मभिः बवर्षुः पुष्पवर्षाणि तदद्भुतमिवाभवत् प्रशशामहते तस्मिन् राक्षसे क्रूरकर्मणि शुद्धा आपो नभश्चैव जहुषुर्देवदानवाः आजग्मुः पतिते तस्मिन् सर्वलोकभयावहे ऊचुश्च सहितास्तुष्टा देवगन्धर्वदानवाः विज्वराः शान्तकलुषा ब्राह्मणा विचरन्त्विति ततोऽभ्यनन्दन् सम्भ्रष्टाः समरे हरियूथपाः तमप्रतिबलम् दृष्ट्वा हतम् नैरृतपुङ्गवम् विभीषणो हनूमांश्च जाम्बवांश्चर्क्षयूथपः विजयेनाभिनन्दन्तस्तुष्टुवुश्चापि लक्ष्मणम् क्ष्वेडन्तश्च प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः लब्धलक्षारघुसुतम् परिवार्योपतस्थिरे लाङ्गूलानि प्रविध्यन्तः स्फोटयन्तश्च वानराः लक्ष्मणो जयतीत्येव वाक्यम् विश्रावयंस्तदा अन्योन्यम् च समाश्लिष्य हरयो हृष्टमानसाः चक्रुरुच्चावच गुणा राघवाश्रयसत्कथाः
तदसुकरमथाभिवीक्ष्य हृष्टाः प्रियसुहृदो युधि लक्ष्मणस्य कर्म परममुपलभन् मनः प्रहर्षम् विनिहतमिन्द्ररिपुम् निशम्य देवाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 90तमः सर्गः।